वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य परमलघुमञ्जूषायां निपातार्थनिरूपणे इवार्थः नयर्थः इति अंशद्वयं पाठयामि। अस्य पाठस्य लेखकः डॉक्टर पंकज कुमार व्यासः। अस्य पाठस्य मुख्याः अंशाः भवन्ति उपसर्गाः निपाताः, तत्र केषां द्योतकत्वं केषां वाचकत्वम् इति विचारः प्रवर्तते। उपसर्गाणां द्योतकत्वम् इति तत्र प्रमाणप्रदर्शनं, ततः निपातानां द्योतकत्वं वाचकत्वं वा इति विचारः। तस्मिन् संदर्भे इव शब्दार्थनिरूपणं, तदुत्तरम् इवार्थविषये नैयायिकानां मतं किम् इति तन्मतस्य अनुवादः, तत्र विचारः। ग्रन्थकारमते इवार्थः कः इति प्रतिपादनम्। अंतिमः अंशः नयर्थः कः, कुत्र भेदः अर्थः, कुत्र अत्यन्ताभावः अर्थः इति विचारः। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः। उपसर्गाणां द्योतकत्वं वा वाचकत्वं वा एवं निपातानां द्योतकत्वं वा वाचकत्वं वा इति विचारः। उपसर्गाः क्रियायोगे चादयो सत्वे इति किल उपसर्गपरिचयः निपातपरिचयः वर्तते। तत्र उपसर्गाणां द्योतकत्वम् एवं निपातानां द्योतकत्वं वा वाचकत्वं वा इति विचारणीयम्। पूर्वस्मिन् पाठे किञ्चित् अध्यापितं वर्तते। तत्र उपसर्ग निपात विषये द्योतकत्वम् उत वाचकत्वम् इति मतभेदः शास्त्रकाराणां वर्तते। तत्र वैयाकरणानाम् अभिप्रायः कः इति ज्ञातव्यम्। निपाताः द्योतकाः साक्षात् क्रियते एवं उपसर्गाः अनुभूयते। उपसर्गानामपि द्योतकत्वं साक्षात् क्रियते, निपातानामपि द्योतकत्वं। परन्तु नागेशभट्टस्य अयम् आशयः क्वचित् निपातानां वाचकत्वमपि क्वचित् द्योतकत्वमपि इति। उपसर्गाणां येन हेतुना द्योतकत्वं तेनैव हेतुना निपातानामपि द्योतकत्वमेव। ग्रन्थकारस्य को वा अभिप्रायः? निपातानां क्वचित् वाचकत्वं क्वचित् द्योतकत्वम् इति। एतत् पूर्वस्मिन् पाठे अध्यापितं वर्तते। तार्किकाः एवं अभिप्रयन्ति साक्षात् क्रियते एवं अनुभूयते, एकत्र उपसर्गाः अन्यत्र निपाताः। उपसर्गाणां द्योतकत्वं, परन्तु निपातानां तावत् वाचकत्वमेव इति नैयायिकानां मतं। तन्मतं विस्तृततया विवेचितं वर्तते मञ्जूषायाम्। उपसर्गाणां द्योतकत्वं तत्र विप्रतिपत्तिः नास्ति। निपातानां वाचकत्वं वाचकत्वमेव इति नैयायिकानाम् आशयः। निपातानामपि द्योतकत्वमेव इति दीक्षितादीनाम् आशयः। परन्तु ग्रन्थकारस्य आशयः अन्यथा वर्तते। तदेव पाठ्यांशे विव्रियते। द्योतकत्वं नाम स्वसमभिव्याहृतपदनिष्ठ वृत्युद्बोधकत्वं, क्वचित् क्रियाविशेषाक्षेपकत्वं।
కదాచిత్ సంబంధ పరిచ్ఛేదకత్వం. ఏవం గ్రంథకారస్య యః అభిప్రాయः వర్తతే సహ అర్థాత్ నిపాతానాం ద్యోతకత్వం ఇది సంపాదితం వర్తతే గ్రంథకృత. అర్థాత్ నైయాయికానాం యన్మతం వర్తతే, నైయాయికానాం మతం కిం, నిపాతానాం వాచకత్వం ఇది మతం నిరాకృతం, ఏవం ద్యోతకత్వం స్థాపితం. అత్ర ఉపసర్గాణాం ద్యోతకత్వం నైయాయికాః కథం అభిప్రయంతి, ఉపసర్గాణాం ద్యోతకత్వం, తదితర నిపాతానాం వాచకత్వం తత్ర యుక్తయః ప్రదర్శయంతి నైయాయికాః. కోశాదికం సాక్షాత్ ప్రత్యక్షతుల్యయోః ఇది కోశం ప్రమాణత్వేన ప్రదర్శయంతి. కోశాదౌ వాచకా ఏవ శబ్దాः తత్ర పఠితాः, ద్యోతకాः ఉపసర్గాः తత్ర నైవ పఠితాः. అతః నిపాతానాం వాచకత్వమేవ ఇది తేషాం అభిప్రాయः. పరంతు ఉపసర్గాణాం ద్యోతకత్వం నిపాతానాం వాచకత్వం ఇది వైషమ్యే బీజం కిమపి నాస్తి, అతః తత్తు న యుక్తం ఇది నైయాయికమతం నిరస్తం వర్తతే. ఏవం ప్రసంగే భూషణసారాది గ్రంథేషు కౌండభట్టాదిభిః అర్థాత్ భూషణే భూషణసారే వా కౌండభట్టేన యాః యుక్తయః వాచకత్వ నిరాకరణాయ ప్రదర్శితాః తత్రాపి దోషః ప్రదర్శితః నాగేశభట్టేన. తన్మతం అనూద్య గ్రంథే నిరాకృతం వర్తతే. ఏతత్ సర్వం స్థాళీపులాకన్యాయేన పూర్వస్మిన్ పాఠే పాఠితం వర్తతే. నైయాయికాః ఆక్షిపन्ति నిపాతానాం యది ద్యోతకత్వం తర్హి అర్ధవత్వం నాస్తి కిల. యది అర్ధవత్వం నాస్తి ప్రాతిపదికత్వం, అర్ధవదధాతురప్రత్యయః ప్రాతిపదికం, ప్రాతిపదిక సంజ్ఞా న సిద్ధ్యేత్ ఇది శంకా కృత. శంకాయాః సమాధానముక్తం గ్రంథకృత జ్యోత్యార్థమాదాయైవ తత్ర నిపాతానాం అర్ధవత్వం వర్తతే, అతః ప్రాతిపదిక సంజ్ఞా సిద్ధ్యతి ఇది. ఏవం రీత్యా కతిచన అంశాः పూర్వస్మిన్ పాఠే అధ్యాపితాः వర్తంతే. అస్మిన్ పాఠే ఉపసర్గాణాం ద్యోతకత్వం తత్ర ప్రమాణ ప్రదర్శనం, ఏవం నిపాతానాం కదాచిత్ ద్యోతకత్వం క్వచిత్ వాచకత్వం ఇది ప్రదర్శనం. తస్మిన్ సందర్భే ఇవార్థః కః ఏవం నయర్థః కః ఇది ఏతే అంశాः అత్ర ఉపపాద్యంతే. ఉపసర్గాణాం ద్యోతకత్వం సిద్ధాంతితం. తస్మిన్ సందర్భే కశ్చన ఆశంకాం కృతవాన్, నిపాతానామివ ఉపసర్గాణామపి యది ద్యోతకత్వం తర్హి గతి నివృత్తివాచకాత్ స్థాధాతోః అర్థాత్ ష్ఠా గతి నివృత్తౌ इति किल. ष्ठाधातोः अर्थः तत्र प्रतिष्ठते, केवलं गत्यर्थः तत्र प्रतीयते. कथं प्रतीयते? गति निवृत्तिवाचकः किल. उपसर्गस्य वाचकत्वे अयं दोषः नास्ति. कुतः? प्रतिष्ठते प्रा इति उपसर्गः वर्तते, उपसर्गस्यैव गतिरूपार्थः इति. एवञ्च उपसर्गरहित स्थाधातोः गति निवृत्तिः अर्थः, उपसर्गयोगे गतिः अर्थः. अतः उपसर्गाणां द्योतकत्वे प्रतिष्ठते इत्यादौ गत्यर्थः कथं लभ्यते इति आक्षेपः कृतः. तस्य समाधानमुच्यते निपातानामिव उपसर्गाणामपि द्योतकत्वमेव. तर्हि प्रतिष्ठते तत्र गतिवाचित्वं कथम् इति शंका जायते.
तस्य समाधानमुक्तं ग्रन्थे धातूनामनेकार्थत्वात् इति। प्रतिष्ठते स्थाधातोः गतिनिवृत्तिः अर्थः एवमेव गतिरपि अर्थः। तर्हि तिष्ठति केवलं स्थाधातोः प्रयोगः यत्र वर्तते तत्र गतिरूप अर्थः कथं न लभ्यते इत्युक्तौ यत्र द्योतकसमभिव्याहारः तत्रैव तादृशार्थलोभः। कुत्र प्रतिष्ठते तत्रैव स्थाधातुनैव अयमर्थः लभ्यते, परन्तु तादृशः अर्थः इदानीम् अत्र उद्बुध्यते केन? प्र इति उपसर्गेण। अतः यत्र प्र इति उपसर्गस्य प्रयोगः तत्रैव सः अर्थः लभ्यते। अतः धातूनाम् अनेकार्थत्वात् उपसर्गस्य द्योतकत्वेपि अयमर्थः लभ्यते। धातूनाम् अनेकार्थत्वं कथं लभ्यते इत्युक्तौ तत्र भाष्यं प्रमाणत्वेन प्रदर्श्यते। भूवादयो धातवः इति सूत्रस्थं भाष्यं तत्र प्रमाणं। भूवादयो धातवः इति सूत्रे भाष्ये किमुक्तं वर्तते? यः तर्हि व्यक्तम् अर्धान्तरं गम्यते तिष्ठति प्रतिष्ठते, उभयं प्रयुक्तं। तिष्ठति प्रतिष्ठते, तिष्ठति व्रजिक्रियायाः निवृत्तिः, प्रतिष्ठते व्रजिक्रिया गम्यते। तेन मन्यामहे उपसर्गकृतम् एतत् येन व्रजिक्रिया गम्यते। बह्वर्था अपि धातवो भवन्ति। स्पष्टतया उक्तं धातूनाम् अनेकार्थत्वं, तदनन्तरम् उपसर्गकृतम् एतत् येन व्रजिक्रिया गम्यते इति। अनेन उपसर्गाणां द्योतकत्वम् इति अयमर्थः लभ्यते। अन्यः अर्थः अपि धातूनाम् अनेकार्थत्वम् इति अर्थद्वयम् अनेन भाष्येन लभ्यते। उपसर्गाणां द्योतकत्व स्वीकारादेव पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण। अत्र वाक्यद्वयं पूर्वं धातुरुपसर्गेण युज्यते पश्चात् साधनेन इति एकं, पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति अन्यत् वाक्यम्। अत्र महान् विषयः वर्तते। असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा व्याख्यानसन्दर्भे नागेशभट्टेन तत्र महता महान् विचारः तत्र कृतः। भट्टोजी दीक्षितस्य आशयः अत्र वाक्यद्वयं वर्तते। पूर्वं धातुरुपसर्गेण युज्यते पश्चात् साधनेन इति। अनन्तरं ज्ञाप्यते अन्यद्वाक्यं प्रत्ययः इत्यादि निर्देशबलात् किमिति? पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति महान् विचारः भाष्यस्थः तत्र कृतः वर्तते परिभाषेन्दुशेखरे। अत्र प्रकृतमनुसरामः। उपसर्गाणां द्योतकत्वम् अङ्गीकृतम्, अत एव पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति कुत्र वर्तते? सुट्कात् पूर्वः उपपदमतिङ् इति सूत्रे भाष्ये। तत्र प्रत्ययः प्रतिपूर्वक इण्गतौ धातोः नेरध्ययने अध्ययने इत्यादि निर्देशाः उपसर्गाणां द्योतकत्वाङ्गीकारे एव संगच्छन्ते। यदि पूर्वं धातुः उपसर्गेण युज्यते इति स्वीक्रियेत, अर्थात् उपसर्गयोगः, तर्हि प्रतिपूर्वक इण् धातुः अच् प्रत्ययः प्रति इ आ अधिपूर्वक इङ् अध्ययने इङ् धातुः नित्यमधिपूर्वः ल्युट् प्रत्ययः अधि इ प्रति इ पूर्वं धातुः उपसर्गेण युज्यते, अतः प्रत्ययः न कृतः। सवर्णदीर्घः
तर्हि प्रत्ययः अध्ययनम् इति निर्देशानाम् इत्यादि निर्देशानाम् असङ्गतिः स्यात्। अतः पूर्वं धातुः साधनेन युज्यते। अर्थात् प्रथमतः सवर्णदीर्घः न भवति। ये आ प्रत्ययः प्रत्ययप्रयुक्तं कार्यं सार्वधातुकार्धातुकयोः गुणः अयादेशः अय अनन्तरं यनादेशः प्रत्ययः एवमेव अयन अध्ययन एतादृशरूपसिद्धिः भवति। अतः उपसर्गाणां द्योतकत्वम्। एवम् उपास्यते गुरुः उपास्यते अत्र असधातुः अकर्मकः। यदि पूर्वं धातुः उपसर्गेण युज्यते इति पक्षः स्वीक्रियेत तर्हि इदानीं धातुत्वम् उप अस् तर्हि उप इत्यस्मात् पूर्वमेव उपसर्गात् पूर्वमेव अडागमः लुङ् लङ् लृङ्क्षु अडुदात्तः अट् उदात्तः। धातुः कः अडादि व्यवस्था तत्र न युज्येत, तत्र हानिः स्यात्। एवञ्च पूर्वं धातुः साधनेन युज्यते इति पक्षः अवश्यं स्वीकार्यः। अयमेकः अंशः। उपसर्गाणां द्योतकत्वेन उपासनारूपार्थः असधातोरेव अर्थात् धातूनाम् अनेकार्थत्वात्। अतः सकर्मकत्वेन कर्मणि लकारः सिद्ध्यति। अतः कर्मणि लकार संपादनम् एकं प्रयोजनम्। तत्र उपसर्गाणां द्योतकत्वाङ्गीकारे इदमेकं प्रयोजनम्। एवम् अडादि व्यवस्था संपादनमपि अन्यत् प्रयोजनम्। इमां व्यवस्थां मनसि कृत्य भाष्ये किमुक्तं? पूर्वं धातुरुपसर्गेण युज्यते पश्चात् साधनेन नैतत्सारम्। पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण साधनं हि क्रियां निर्वर्तयति ताम् उपसर्गः विशिनष्टि। सत्यमेव एतत् यस्त्वसौ धातूपसर्गयोः अभिसम्बन्धः तम् अभ्यन्तरं कृत्वा धातुः साधनेन युज्यते अवश्यं चैतद् विज्ञेयम्। यो ह्येव मन्यते पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति तस्य आस्यते गुरुणा इत्यकर्मकः उपास्यते गुरुः इति केन सकर्मकः स्यात् इति भाष्यम्। अनेन भाष्येण किं लभ्यते? उपसर्गाणां द्योतकत्वं पूर्वं धातुः साधनेन युज्यते धातोरेव अयमर्थः। अतः धातोः सकर्मकत्वेन कर्मणि लकारः सिद्ध्यति इति। अर्थात् पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति कथम् अनयोः समन्वयः? पूर्वं धातुरुपसर्गेण युज्यते पश्चात् साधनेन, पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण, अनयोः एकवाक्यता कथम् इत्युक्तौ परिभाषेन्दुशेखरे निरूपितं वर्तते। पूर्वं धातुरुपसर्गेण युज्यते नाम उपसर्गसंज्ञकशब्देन युज्यते इति नार्थः। उपसर्गज्योत्यार्थेन धातोः सम्बन्धः। एवञ्च असधातोः उपसर्गेण यः अर्थः उपासनारूपः द्योच्यते तेन सम्बन्धः। अतः सकर्मकत्वं कर्मणि लकारः सिद्ध्यति। पश्चात् साधनेन साधनप्रयुक्तकार्याणि प्रवर्तन्ते। तदनन्तरम् उपसर्गेण नाम इदानीम् उपसर्गसंज्ञकशब्देन योगः इत्यर्थः। एवम् अनयोः परिभाषयोः भिन्नवाक्यत्वं न
किन्तु एकवाक्यत्वम् इति नागेशभट्टस्य अभिप्रायः। धातूपसर्गयोः अभिसंबन्धम् अभ्यन्तरीकृत्य धातुः साधनेन युज्यते इति किल पूर्वं प्रतिपादितम्। धातूपसर्गयोः अभिसंबन्धम् अभ्यन्तरीकृत्य नाम उपसर्गज्योत्यार्थेन धातोः प्रथमतः सम्बन्धः इति। हरिणा उक्तं धातोः साधनयोगस्य भाविनः प्रक्रमाद्यथा धातुत्वं कर्मभावश्च तथान्यदपि दृश्यताम् बुद्धिस्तादभिसंबन्धात् तथा धातूपसर्गयोः अभ्यन्तरीकृतो भेदः पदकाले प्रकाशते इति। अभ्यन्तरीकृतः भेदः पदकाले प्रकाशते इति। बुद्धिस्थः एवं उपसर्गज्योत्यार्थः धातुना उच्यते इति। बुद्धिस्थः एवञ्च तेन अर्थेन योगात् धातोः सकर्मकत्वम् अतः अकर्मकधातोरपि कर्मणि लकाराः सिद्ध्यन्ति। कर्मणि लकारः तत्र सिद्ध्यति। परन्तु अयम् अर्थः इति कदा लभ्यते? यदा उपसर्गेण युज्यते। अतः उपसर्गः द्योतकः भवति तदानीं तादृशार्थस्य उद्बोधः भवति। तादृशार्थः तत्र प्रकाशते। अयमेव अर्थः परमलघुमञ्जूषाकृत विवेचितः वर्तते। कथं विवेचितं? यथा भावि साधन संबंधाश्रयेण क्रियावाचित्वमाश्रित्य धातु संज्ञा उच्यते। अयमेकः अंशः। यथा च धातोः कर्मणः तत्र सन्प्रत्ययः विधेयते। सन्प्रत्यये चिकीर्षिते भावि इशिकर्मत्वमाश्रित्य समानकर्तृकात् इशिकर्मत्वमाश्रित्य उपक्रमे एव विशिष्टक्रियावाचकत्वं तत्र तस्य आश्रीयते। एवञ्च धातूपसर्गयोः संबन्धं बुद्धिविषयीकृत्य उपसर्गार्थकृतः विशेषः धातुनैव अभ्यन्तरीकृतः पदप्रयोगकाले उपसर्ग संबंधे सति प्रकाशति। कस्य? श्रोतुः। उपसर्गयोगात् प्रागेव धातुनैव उपसर्गार्थविशिष्टः स्वार्थः उच्यते। अर्थात् उपसर्गज्योत्यार्थेन साकं धातोः संबन्धः। अयमर्थः पूर्वं धातुः साधनेन अर्थात् पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्यस्य अयमर्थः। एवञ्च पूर्वं धातुः साधनेन युज्यते उपसर्गाणां द्योतकत्वे अयं संगच्छते इति एतादृशाः विषयाः उपपादिताः। इदानीं निपातानां द्योतकत्वं वा वाचकत्वं वा तदपि पूर्वम् उक्तम् अध्यापितं वर्तते। यथा उपसर्गाणां द्योतकत्वं सिद्धान्तितं नैयायिकैरपि तद् अङ्गीकृतं। तद्वत् निपातानामपि द्योतकत्वम् इति। परन्तु नैयायिकाः उपसर्गवत् निपातानां द्योतकत्वं नाङ्गीकुर्वन्ति। निपातानां वाचकत्वमेव इति। दीक्षितादयः उपसर्गाणां यथा द्योतकत्वं तद्वत् निपातानामपि द्योतकत्वमेव इति दीक्षितादीनाम् आशयः। परन्तु नागेशभट्टेन किं सिद्धान्तितं वर्तते? निपातानां स्थलभेदेन क्वचित् वाचकत्वं कुत्रचित् निपातानां द्योतकत्वम्
एवं सिद्धान्तितं वर्तते। एतत् सर्वं पाठितम्। इदानीं निपातस्य इव इत्यस्य कः अर्थः? अर्थात् केषाञ्चित् निपातानाम् अर्थविवेचनम् अत्र क्रियते। तत्र आदौ इवार्थः, इव शब्दार्थः कः इति। चन्द्र इव मुखम्, इव शब्दस्य सादृश्यमर्थः इति नैयायिकादीनां मतम्। आलङ्कारिका अपि एवमेव अभिप्रयन्ति। तत्र इव शब्दार्थः सादृश्यं, तत्रैव इव शब्दस्य शक्तिः वा लक्षणा वा भवतु नाम। सादृश्ये चन्द्रपदार्थस्य निरूपितत्वसम्बन्धेन अन्वयः। सादृश्यानुयोगी मुखम् इति बोधः जायते इति। चन्द्रपदार्थः इव पदार्थे सादृश्ये प्रतियोगित्वेन अन्वेति, प्रतियोगितासम्बन्धेन अन्वेति। सादृश्यञ्च आश्रयतासम्बन्धेन मुखे अन्वेति। अत्र सन्दर्भे कश्चन न्यायः प्रस्तुतः वर्तते। नैव युक्तमन्यसदृशाधिकरणे तथा ह्यर्थगतिः इति। अस्य को वार्थः? यत्र स्थले नैयुक्तं वर्तते इव युक्तं वर्तते तत्र अन्य सदृश, अर्थात् तत्सदृशं तद्भिन्नं तत्र बोध्यते इत्यर्थः। चन्द्र इव इत्युक्तौ तत्र इव युक्तं वर्तते। तस्मिन् स्थले चन्द्रभिन्नं चन्द्रसदृशम् इत्यर्थः बोध्यते इति। अत्र विशेषः वर्तते। इव शब्द घटितं यत् स्थलं वर्तते अथवा नै घटितं यत् स्थलं वर्तते तत्र स्वसदृशं स्वभिन्नम् उभयं बोध्यते इत्युक्तम्। नैव युक्त न्यायबलात् अयमर्थः लभ्यते। इदं नैव युक्त न्यायः वृषादिभ्यः भुव्यच्वेर्लोपश्च हलः इति सूत्र व्याख्यान संदर्भे भाष्ये पठितं वर्तते। एवञ्च इव शब्द समभिव्याहृतः यः वर्तते तेन स्वभिन्नः स्वसदृशः बोध्यते। लक्षणया वा अथवा अप्रसिद्ध्या शक्त्या वा। अत्र मतभेदः वर्तते परमलघुमञ्जूषायां मञ्जूषायाञ्च भवतु। अत एव चन्द्र इव मुखम् इत्यत्र चन्द्रशब्दः चन्द्रसदृशार्थबोधकः, इव शब्दः तत्र तात्पर्यग्राहकः। इदमेव द्योतकत्वं नाम। स्वसमभिव्याहृत पदस्य अर्धान्तरशक्त्युद्यो उद्बोधकत्वमेव द्योतकत्वं नाम। इव इति निपातस्य द्योतकत्वम् अंगीक्रियते। तत् समभिव्याहृतं पदं किं? चन्द्रः। चन्द्र इव मुखं, प्रकृते चन्द्र इति पदं। तस्य यो अर्थः तदपेक्षया तदतिरिक्तः यः वर्तते तस्य द्योतकः प्रकृते इव शब्दः नाम चन्द्रसदृशः, चन्द्रसदृशम् इति। एतादृशं चन्द्रसदृशं चन्द्रभिन्नं तत्सदृशं तद्भिन्नं एतादृशम् अर्थं तत्र बोधयति। अत्र नैयायिकाः एवम् अभिप्रयन्ति। इवार्थः सादृश्यं। तत्र पूर्वं किमुक्तम्? इवस्य द्योतकत्वम् उपपादितम्। इदानीम् इवस्य वाचकत्वम् उपपाद्यते नैयायिकमतरीत्या। तत्र इव इत्यनेन सादृश्यम् उच्यते। नैयायिकानाम् अयम् अभिप्रायः। चन्द्रपदस्य चन्द्र एव अर्थः। चन्द्रप्रतियोगिकसादृश्यं वा इति इव इति द्योतकं भवति। अतः चन्द्रशब्देन
చంద్రప్రతియోగిక సాదృశ్యముచ్యతే ఇది పూర్వం ఉపపాదితం. పరంతు నైయాయికానాం ఆశయः ఇవార్థः సాదృశ్యం నామ ఇవ ఇది నిపాతः వాచకः తత్ర చంద్రస్య చంద్రపదార్థస్య ప్రతియోగిత్వేన అన్వయः ముఖస్య అనుయోగితయా ఇవార్థ సాదృశ్యే అన్వయः ఏవంచ తత్ర చంద్రప్రతియోగిక సాదృశ్యానుయోగి ముఖం ఇది ఏవం రీత్యా బోధః జాయతే ఇవాదీనాం అర్థాత్ నిపాతానాం సర్వత్ర వాచకత్వమేవ ఇది నైయాయికానాం ఆశయः. భవతా కిముక్తం చంద్రపదార్థస్య క్రియాయాం అన్వయः నాస్తి కుత్ర అన్వయः ఇత్యుక్తౌ ఇవార్థः నిపాతः వాచకः తేన సాదృశ్యం అభిధీయతే తత్ర చంద్రపదార్థస్య అన్వయः భవతి. ఏవం చేత్ కర్మణి ప్రయోగే వా కర్తరి ప్రయోగే వా చంద్రపదార్థస్య ఇవార్థ సాదృశ్యే అన్వయः వర్తతే. చంద్రముఖయోః చంద్రమివ ముఖం తత్ర సమానాధికరణ్యం నాస్తి. ఏవంచ సమానాధికరణ్యాభావాత్ తత్ర సమాన విభక్తికత్వం కుత్ర చంద్రమివ ముఖం పశ్యామి సమాన విభక్తికత్వం నోపలభ్యతే చంద్రం ఇది కర్మణి ద్వితీయాయాః అనుపపత్తిః ఇది అయమేకः అంశः. తదేవ ఉపపాద్యతే. చంద్ర ఇవ ముఖం దృశ్యతే ఇవ శబ్దः సాదృశ్యస్య వాచకः. తదనీం ముఖస్య చంద్రేణ సమానాధికరణ్యం న సంభవతి. కుతః ఇవ శబ్దవాచ్యార్థ సాదృశ్యే చంద్రపదార్థస్య ప్రతియోగిత్వేన అన్వయः. ఏకత్ర విశేషణం అపరత్ర విశేషణత్వేన నాన్వేతి. అతః చంద్రముఖయోః తత్ర అన్వయः వక్తుం నైవ శక్యతే. తదానీం దోషः అత్ర ఉచ్యతే. తయోః సమానాధికరణ్యాభావేన తింగా చంద్రశబ్దస్య అభిధానం నాస్తి. చంద్ర ఇవ ముఖం దృశ్యతే ముఖం దృశ్యతే ఉభయోరపి ప్రథమాంతత్వం. పరంతు సమానాధికరణ్యాభావేన ముఖం అభిహితం దృశ్యతే చంద్రస్య అభిధానం నాస్తి. తరిహి అనభిహితే కర్తరి తృతీయా విభక్తి స్యాత్ ప్రథమా న స్యాత్. చంద్ర ఇవ ముఖం దృశ్యతే అత్ర దోషః. చంద్రమివ ముఖం పశ్యామి పూర్వత్ర ఉభయోరపి ప్రథమాంతత్వం అత్ర ఉభయోరపి ద్వితీయాంతత్వం. చంద్రమివ ముఖం పశ్యామి అత్ర చంద్రశబ్దాత్ ఉక్త రీత్యా ద్వితీయా న స్యాత్ అయం దోషః. కించ ఇవ శబ్దార్థ సాదృశ్యస్య ప్రతియోగిత్వాత్ చంద్రపదార్థస్య ఇవ శబ్దార్థేన సహ భేద సంబంధాత్ చంద్రపదే షష్ఠీ విభక్తిః ప్రతియోగ్యనియోగి భావः ఇత్యుక్తం తర్हि చంద్రపదాత్ షష్ఠీ ప్రసజ్యేత. ఇదానీం గ్రంథకారः నైయాయికమతం నిరస్య స్వమతం స్థాపయతి. ఇవ శబ్దస్య ఉపమానతా ద్యోతకత్వం ఇది స్వసమభివ్యాహృత శబ్దస్య ఉపమానత్వం ద్యోతయతి. కః ఇవ శబ్దః ఇది గ్రంథకారస్య ఆశయः. తదేవ వివ్రియతే. ఉపమానత్వం ఉపమానోపమేయ
ఉభయనిష్ట సాధారణ ధర్మవత్వేన ఈషదితర పరిచ్ఛేదకత్వం ఉపమానత్వం తద్ధర్మవత్తయ పరిచ్ఛేద్యత్వం ఉపమేయత్వం ఉపమానత్వం పరిచ్ఛేదకత్వం పరిచ్ఛేద్యత్వం ఉపమేయత్వం సాధారణ ధర్మ సంబంధ క్వచిత్ విశేషణతయా అన్వేతి క్వచిత్ విశేషణతయా. ఉదాహరణమేకం చంద్ర ఇవ ఆహ్లాదకం ముఖం చంద్ర ఇవ ఆహ్లాదకం ముఖం అత్ర బోధః కథం ఇత్యుక్తౌ విశేషణతయా అత్ర ధర్మః విశేషణతయా అన్వేతి. ఆహ్లాదకోపమానభూత చంద్రాభిన్నం ఆహ్లాదకం ముఖం ఇది బోధః. ఆహ్లాదయతి కుత్ర చంద్ర ఇవ ముఖం ఆహ్లాదయతి తత్ర ఉపమానభూత చంద్రకర్తృక ఆహ్లాద అభిన్నః ముఖకర్తృకః ఆహ్లాదః విశేష్యతయా. ఏతత్ సర్వం ఉపమానాని సామాన్యవచనైః ఇది సూత్రే భాష్యే స్పష్టం ఇది గ్రంథకృత ఉపపాదితం వర్తతే. ప్రథమ స్థలే చంద్రముఖ ఉభయనిష్ట ఆహ్లాదకత్వరూప సాధారణ ధర్మవత్వేన పరిచ్ఛేదకత్వం తస్య ఏవం కస్య చంద్రస్య పరిచ్ఛేద్యత్వం ముఖస్య సాధారణ ధర్మః ఏవం చంద్రనిష్ఠః భవతి ఏవం ముఖనిష్ఠోపి భవతి. అర్థాత్ సాధారణ ధర్మ సంబంధః ఉపమానేన ఏవమేవ ఉపమేయేనాపి. ఏతదపి ద్యోతయతి ఇవ శబ్దః. ఉపమానత్వం ద్యోతయతి ఏవమేవ ఉపమానే ఉపమేయే ఉభయత్ర సాధారణ ధర్మ సంబంధః ఇతి అత్రాపి తాత్పర్యగ్రాహకः భవతి ఇవ శబ్దः. నై స్థలద్వయే దృశ్యతే సమస్తస్థలే అసమస్తస్థలే అసమస్తస్థలే పునః ద్విధా దృశ్యతే. ఘటః పటో న అత్ర ఘటో నాస్తి అఘటః ఏవం స్థలత్రయం. అత్ర ప్రసిద్ధ కారికా వర్తతే ద్వౌ నయౌ సమాఖ్యాతౌ పర్యుదాస ప్రసజ్యకౌ పర్యుదాసః సదృగ్రాహీ ప్రసజ్యస్తు నిషేధకృత్ సాదృశ్యం పర్యుదాస స్థలే ప్రసజ్య ప్రతిషేధ స్థలే నిషేధః. కుత్ర పర్యుదాసః కుత్ర ప్రసజ్య ప్రతిషేధః ఇది జ్ఞాతవ్యం. ప్రాధాన్యం హి విధేర్యత్ర ప్రతిషేధే అప్రధానతా పర్యుదాసః సవిజ్ఞేయః యత్రోత్తరపదేన ననయ్ ఉత్తరపదేన యత్ర నయర్థస్య అన్వయః ఉత్తరపదార్థేన సాకం నయర్థస్య అన్వయః తత్ర పర్యుదాసః. అప్రాధాన్యం విధేర్యత్ర ప్రతిషేధే ప్రధానత పూర్వత్ర అప్రధానత్వం అత్ర ప్రధానత్వం. ప్రసజ్య ప్రతిషేధోయం క్రియయా సహ యత్ర నయ్ క్రియాపదేన అన్వేతి తత్ర ప్రసజ్య ప్రతిషేధః. ఆరోప విషయత్వం నై పర్యుదాస ద్యోత్యం. పర్యుదాస స్థలే నయా ఆరోపితత్వం ద్యోత్యతే. ఆరోప విషయ ద్యోతకత్వం చ నయః స్వసమభివ్యాహృత ఘటాదిపదానాం ఆరోపిత ప్రవృత్తి నిమిత్త బోధకత్వే తాత్పర్యగ్రాహకత్వం. అర్థాత్ ప్రవృత్తి నిమిత్తం కిం ఘటత్వ బ్రాహ్మణత్వాదికం. బ్రాహ్మణః ఇత్యత్ర బ్రాహ్మణత్వం ఘట ఇత్యత్ర ఘటత్వం. తస్మాత్ అబ్రాహ్మణః ఇత్యత్ర ఆరోపిత బ్రాహ్మణత్వవాన్ ఇది బోధః జాయతే. అత్ర ఆరోపః ఇత్యుక్తం తస్య సామాన్యతః అత్ర సమన్వయः క్రియతే.
आरोपः वस्तुतः तत्र नास्ति परन्तु अस्तीति धिया तत्र आरोप्यते इति तस्य समन्वयः क्रियते। तदभाववन्निष्ठ विशेष्यता निरूपित तन्निष्ठ प्रकारताक प्रतीति विषयत्वम् आरोपितत्वम्। तदभाववति अर्थात ब्राह्मणत्वाभाववति ब्राह्मणत्वाभाववान् क्षत्रियः क्षत्रियनिष्ठा विशेष्यता तन्निरूपिता या प्रकारता इत्युक्तौ ब्राह्मणत्वनिष्ठा प्रकारता आरोपित ब्राह्मणत्ववान् इति किल तन्निरूपिकाया प्रतीतिः तत्प्रतीति विषयीभूतः अब्राह्मण क्षत्रियादिः इति अत्र समन्वयः। अन्यत्रापि एवमेव समन्वयः कर्तव्यः। आरोपितत्वं नया ज्योत्स्यते आरोपित ब्राह्मणत्ववान् इत्युक्तम्। अतएव उत्तरपदार्थ प्रधानः नैतत्पुरुषः इति प्रवादः संगच्छते। नो चेत् अब्राह्मणः यदि पूर्वपदार्थ प्रधानः तर्हि असत्वं प्रधानं भवति। उत्तरपदार्थ प्रधानः तत्पुरुषः इति प्रवादः असंगतः स्यात्। प्रवृत्तिनिमित्त आरोपः इत्युक्तम्। कुत्र भवति? पर्युदासस्थले। अतएव किमुक्तं? पर्युदासः सदृशग्राही इति प्रवादः पूर्वमुक्तः। पर्युदासे यः निषेधः वर्तते सः आर्थः। अतएव कारिकायां किमुक्तं? विधेरेव प्राधान्यात् यो निषेधार्थः सः आर्थसम्बद्धः न तु साक्षात् नैशब्देन इति। एवञ्च नयः द्योतकत्वं नयः द्योतकत्वेन आरोपित ब्राह्मणत्ववान् इति बोधः जायते। तर्हि ब्राह्मणभिन्नः अथवा तत्सदृशः इति कथम्? अयं बोधस्तावत् आर्थिकः इति मञ्जूषाकाराणाम् आशयः।